नमस्ते प्रिय प्रेक्षकः। अत्र श्रीमद्वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मयोगमिति तृतीय अध्यायात् समुद्धृतः अष्टमः श्लोकः अत्राहं पठामि। नियतं कुरु कर्म त्वं कर्मज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्धेत अकर्मणः। नियतं कुरु कर्म त्वं कर्मज्यायः हि अकर्मणः शरीरयात्रा अपि च ते न प्रसिद्धेत अकर्मणः। नियतं कर्म त्वं कुरु हि कर्म अकर्मणः ज्यायः अकर्मणः ते शरीरयात्रा अपि च न प्रसिद्धेत। विहितम् अथवा निश्चितं कर्म त्वम् अनुष्ठीय। यतः कर्म अकरणात् श्रेष्ठं भवति कर्मकरणं। कर्माभावे तव शरीर संरक्षणमपि असाध्यं भवेत्। धन्यवादः।